ओं नमः पाणिनिकात्यायन पतंजलिभ्यः शब्दविद्या संप्रदायकर्तृभ्यः वंश ऋषिभ्यः नमो महद्भ्यो गुरुभ्यः सभाध्यक्षेभ्यः उपस्थितेभ्यः सर्वेभ्यः पंडितेभ्यश्च मदीयाः प्रणामाः समर्प्यन्ते। अहं सिद्धान्तकौमुद्यां स्त्रीप्रत्ययप्रकरणे स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् इति सूत्रमधिकृत्य किञ्चित् व्याख्यातुम् इच्छामि। स्वाङ्गाच्चोपसर्जनादसंयोगोपधात् इति सम्पूर्णं सूत्रम्। स्वाङ्गात् च उपसर्जनात् असंयोगोपधात् इति पदविभागः। अत्र ज्ञाप्रातिपदिकात् इति सूत्रात् प्रातिपदिकात् इति स्त्रियाम् इति प्रत्ययः इति परश्च इति च अधिक्रियते। अत्र अजाद्यतष्टाप् इति सूत्रात् अतः इति, अन्यतो ङीष् इति सूत्रात् ङीष् इति, अस्वाङ्गपूर्वपदाद्वा इति सूत्रात् वा इति च अनुवर्तते। अत्र उपसर्जनात् इति असंयोगोपधात् इति च स्वाङ्गात् इत्यस्य विशेषणम्। अनन्तरम् अतः स्वाङ्गात् इति अतः इति च प्रातिपदिकात् इत्यस्य विशेषणम्। येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिः बोध्यते। तथा च असंयोगोपधम् उपसर्जनं यत् स्वाङ्गं तदन्तात् अदन्तात् प्रातिपदिकात् परतया ङीष् प्रत्ययः वा स्यात् इति सूत्रार्थः लभ्यते। अत्र स्वस्य अङ्गं स्वाङ्गम् इति व्युत्पत्त्या कस्यचित् अवयविनः यत् अङ्गं तत् स्वाङ्गम् इति स्वीकृत्य क्वचित् समन्वयः प्रदर्श्यते। इतः परं स्वाङ्गं नाम किम् इति लक्षणत्रयेण विव्रियते ग्रन्थकारेण। प्रकृते अस्य सूत्रस्य उदाहरणानि चन्द्रमुखी इत्यादीनि। चन्द्र इव मुखं यस्याः सा इति विग्रहे बहुव्रीहि समासे चन्द्रमुख इति भवति। तत्र मुखशब्दः पूर्वोक्तव्युत्पत्त्या स्वाङ्गं भवति। तच्च चन्द्रमुखी कन्या इत्यादौ बहुव्रीहिवाच्यस्य अन्यपदार्थस्य विशेषणं भवति। अतः मुखम् उपसर्जनं भवति। उपसर्जनीभूतस्वाङ्गवाचकः मुखशब्दः संयोगोपधा नास्ति। तादृश अवयवः स्त्री कन्यायाः इदानीं तादृशमुखशब्दान्तं चन्द्रमुख इति प्रातिपदिकम् अदन्तं च वर्तते। अतः प्रकृतसूत्रेण ङीष् प्रत्यये चन्द्रमुख इति जाते यस्येति च इति सूत्रेण चन्द्रमुख इत्यत्र तत् उक्तं। चन्द्रमुख इत्यत्र अन्त्य अकारस्य लोपे चन्द्रमुखी इति भवति। ततः सुप्रत्यये कृते लोपे चन्द्रमुखी इति भवति। अत्र ङीष् प्रत्ययस्य विकल्पतया अभावपक्षे अजाद्यतष्टाप् अदन्तत्वात् अजाद्यतष्टाप् इति सूत्रेण टाप् प्रत्यये चन्द्रमुख आ इति जाते सवर्णदीर्घे चन्द्रमुख इति भवति। अत्र काचित् शङ्का जायते। सूत्रे उपसर्जनात् इति पदं व्यर्थं। किमर्थमित्युक्ते बहुव्रीहेश्चान्तोदात्तात् इति सूत्रात् बहुव्रीहेः इत्यस्य अनुवृत्त्यैव सिद्धेः। तथा हि बहुव्रीहेः इत्यस्य अनुवृत्तौ तदा सूत्रार्थः असंयोगोपधं यत् स्वाङ्गं तदन्तात् अदन्तात् बहुव्रीहेः ङीष् प्रत्ययः वा स्यात् इति सिद्ध्यते। वस्तुतः चन्द्रमुख इति स्वाङ्गान्त बहुव्रीहिः। तत्र मुखरूपं स्वाङ्गं बहुव्रीहि समासे अन्यपदार्थं प्रति उपसर्जनमेव भवति। ततश्च ङीष् सिद्ध्यत्येव। एवमेव चन्द्रमुख इत्यत्र ङीष् सिद्धे पुनः तत्र ङीष् सिद्ध्यर्थं सूत्रे उपसर्जन इति पदं किमर्थं प्रयुक्तं पाणिनिना इति शङ्का जायते। तस्याः शङ्कायाः किं समाधानम् इत्युक्ते सूत्रे उपसर्जनात् इति पदम् अनुक्त्वा बहुव्रीहेः इत्यस्य अनुवर्त्येत तदा चन्द्रमुख इत्यादि बहुव्रीहि समासेभ्यः एव ङीष् स्यात्।
न तु तत्पुरुष अतिकेशादि तत्पुरुषसमासेभ्यः। केशान् अतिक्रान्ता इति विग्रहे अर्थात् अति केश शस् इति अलौकिकविग्रहे अतिकेश अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति वार्तिकेन तत्पुरुषसमासे जाते अति केश शस् अति इत्यस्मात् सुप्रति परन्तु अस्माकं पाठः एवमेव आसीत् सुबन्तेन साधु समासः तदानीं प्रत्येकमेकसावमाने अतिसु इति कुत्रचित्तु सरलतया यद्यते इदानीम् अव्ययादाप्सुकः इति स्वीकृतवन्तः कुत्रचित् अत्यन्तम् अपेक्षा भवति समासोत्पत्ति पर्यन्तमपि सुखु मर्यादासूत्रं बाधित्वा न स्थापित्वा भवति इति अभिहनिः तत्पुरुषसमासे जाते अतिकेश इति भवति। तत्र केशरूपं स्वाङ्गम् अतिक्रान्तार्थं प्रति उपसर्जनमेव भवति, परन्तु अतिकेशादिशब्दाः बहुव्रीहिसमासाः न भवन्ति। तथापि अत्र ङीष् इष्टः। बहुव्रीहेः इत्यस्य अनुवृत्तौ अतिकेशादिषु बहुव्रीहित्वाभावात् अत्र ङीष् सिद्ध्यर्थं पाणिनिना सूत्रे उपसर्जनात् इति पदं न कर्तव्यः। अतः अतिकेशादिषु अपि ङीष् सिद्ध्यत्येव। अनन्तरं सूत्रे असंयोगोपधात् इति पदस्य अभावे सुगुल्फा इत्यत्रापि सूत्रप्रवृत्त्या ङीशापत्तिः। शोभनौ गुल्फौ यस्याः सा इति विग्रहे बहुव्रीहिसमासे सुगुल्फा इति भवति। अत्र उपसर्जन संयोगोपध गुल्फरूप स्वाङ्गवाचकत्वात् अत्र ङीष् स्यात्, स च अनिष्टः। एवं एतादृशदोषवारणार्थं स्वाङ्गात् इत्यस्य असंयोगोपधात् इति विशेषणं दत्तं। दत्ते तादृग्विशेषणे सुगुल्फा इत्यस्य संयोगोपधस्वाङ्गान्तत्वेन असंयोगोपधस्वाङ्गान्तत्वाभावात् अत्र ङीष् न भवति। अनन्तरं सूत्रे उपसर्जनात् इति पदस्य अभावे शिखा इत्यत्रापि ङीष् असंयोगोपधत्वं कुत्र विशेषणं? असंयोगोपधत्वं कुत्र विशेषणं? स्वाङ्ग असंयोगोपधस्वाङ्गस्य अभावात् इत्येव अलं किल। स्वाङ्गान्तत्वं यानि भ्रमः कुत्र जायते? समीचीनं भोः, समीचीनम्। अत्र स्वाङ्गम् असंयोगोपधम् असंयोग एवमेव वक्तुं शक्यते किल इति। प्रायशः अत्र स्वाङ्गं संयोगोपधम् असंयोगोपधत्वविशेषणादाने समीचीनम्। असंयोगोपधस्वाङ्गान्तत्वादेव इति वा स्वाङ्गान्तत्वाभावं तावत्पर्यन्तं किमर्थमिति तद् वार्यते भोः। एवम् उच्यते चेत् वार्यते। तत्र कुत्र इदं दीयते इति स्पष्टं
संयोगोपदत्वात् अत्र न भवति अत्र न भवति। साङ्गवाचकशब्दस्य संयोगोपदत्वात् असंयोगोपदत्वाभावात् अत्र ङीष् न भवति किञ्चित् समीचीनं भवति मम भाति कुतः इत्युक्तौ एवं पाठः नाभ्यस्तः किञ्चित् कथने सम्प्रदाये एवमेव वाक्यानि अभ्यस्तानि वर्तन्ते न किञ्चित् विलक्षणतया भाति अतः मया सूत्रे उपसर्जनात् इति पदस्य अभावे शिखा इत्यत्रापि ङीष् स्यात् इति दोषः दत्तः कौमुद्यां तस्य अयमाशयः स्यात् शिखा इति असंयोगोपध स्वाङ्गवाचकः तत्र व्यपदेशवद्भावेन स्वाङ्गान्तत्वमपि भवति स्वाङ्गवाचक किं अवयवः स्वाङ्गत्वम् अस्ति चेत् अलं भोः स्वाङ्गत्वं कीदृशं विवक्षितं इदानीं स्वस्य अवयवः स्वस्य अवयवः स्वस्य इत्युक्ते किमपि अवयविनः कस्यचित् अवयवी अवयविनः अवयवः इति तावदेव तत् मानवावयववाचकशब्दा एव ग्राह्याः इति सूचयितुं स्वाङ्गशब्दः अन्ये शब्दाः न ग्राह्याः तत् प्रयोजनमपि इदानीम् अस्ति आगच्छति सूत्रे उपसर्जनात् इति पदस्य अभावे शिखा इत्यत्रापि ङीष् स्यात् अतः स्वाङ्गात् इत्यस्य उपसर्जनात् इति विशेषणं दत्तं दत्ते तादृग्विशेषणे शिखपदार्थस्य अन्यपदार्थं प्रति उपसर्जनत्वाभावात् तत्र ङीष् न भवति अनन्तरम् अत्र ताप् न भवति वा ताप् भवत्येव ङीषं बाधित्वा टाप् न भवति इत्युक्तौ किं समाधानं समीचीनं मया किम् उच्यते एवम् उच्यते चेत् इदानीं कस्य सार्थक्यम् उच्यते भवद्भिः उपसर्जनादित्यस्य अभावे शिखा इत्यत्रापि ङीष् स्यात् इति मया कः प्रश्नः क्रियते इदं सूत्रं चन्द्रमुखी चन्द्रचरितम् एवं समीचीनमस्ति एवं एवञ्च शिखा इत्यत्र इदं सूत्रं प्रवर्तते वा तत्सूत्रं प्रवर्तते वा इदं सूत्रम् इत्युक्ते ह्रस्वाकारं दत्वा प्रवर्तते वा इदं सूत्रं इदं सूत्रमेव प्रवर्तते कुतः इत्युक्ते अत्र संयोगोपधः अस्ति उपसर्जनः चेत् तत् सर्वम् अस्ति इति तदेव सूत्रं पर्याप्तं व्याख्यानम् एवमस्ति अजाद्यतापं बाधित्वा विशेषशास्त्रं तदेव विशेषशास्त्रम् इति कृत्वा केवलं ह्रस्वाकारान्तस्य तद्वेदं ह्रस्वाकारान्त स्वाङ्गवाचकस्य तु इदं वेदम् अतः विशेषशास्त्रम् इति सः कथयेत् इति मत्या मया विशेषशास्त्रम् इदं अनन्तरं तदेव तापं बाधित्वा एव समीचीनं विशेषशास्त्रं चेत् इदानीं प्रवर्तते इति वक्तव्यं न किं प्रवर्तेत प्रवर्तेत सत्यं तं बाधित्वा इदानीं टाप् कथम् इत्युक्ते अजादिष्टाप् इत्यनेव टाप् भवति समीचीनम् अनेन सूत्रमस्ति तेन सूत्रेण टाप् प्राप्तः परन्तु विशेषशास्त्रम् इति कृत्वा तत् बाधित्वा इदं सूत्रं प्रवर्तते विशेषशास्त्रमिति कृत्वा इत्येव समाधानम् अन्य समाधानं किमपि नास्ति विशेषशास्त्रम् एव अपि च सर्वथा सर्वत्र एवमेव टापः प्रवृत्ति यतः अस्माकारां तादेव अयं ङीष् प्रत्ययः वेदः सर्वत्र एवमेव प्रवर्तेत टाप् एव प्रवर्तेत चेत् सूत्रं व्यर्थमपि स्यात् परन्तु उपसर्जनं पाक्षिकत्वेपि विशेषशास्त्रे बाधकं नास्ति परन्तु मया तत्र संशयः आगतः उपसर्जनपदसार्थक्यम् इदानीम् उच्यते उपसर्जनपदाभावे इदं सूत्रं प्रवर्तते सूत्रस्य इदानीं सूत्रस्य सर्वथा वैयक्त्यं नास्ति यतः उपसर्जने चरितार्थः चन्द्रमुखी इत्यत्र उपसर्जने
आदौ तु सम्पूर्णसूत्रविषये आलोच्यते चेत् सम्पूर्णसूत्रं व्यर्थं नापत्रौ इदं सूत्रं व्यर्थम् इदानीम् उपसर्जनपदसार्थक्यम् उच्यते सूत्रसार्थक्यं न उपसर्जनपदसार्थक्यम् उच्यते एवञ्च इदानीम् उपसर्जनपदाभावे उपसर्जनत्वं यत्र अस्ति तत्र न प्रवर्तते इति नास्ति खलु सत्यमेव इदानीम् उपसर्जनपदाभावे शिखा इत्यत्र टाप् कुतो न भवति इति प्रश्नः समाधानं एकं स्यात् किं वैयर्थ्यं नास्ति इदानीं वैयर्थ्यं नास्ति अनुपसर्जने चेत् तत्रापि अहं वक्तुं शक्यते वा अनुपसर्जने तत् सूत्रं प्रवर्तते वा अशिखा इति अन्यत्र क्वचित् कौमुद्याः सुशिखा इति परन्तु अस्माभिः दृश्यमानः शिखा इत्येव अस्ति व्याख्यानेषु अपि पदनुसारेणैव उक्तम् अत एव तेन एवम् अभिप्रायः स्यात् इत्येव तथा नास्ति तदा न शिखा अशिखा इति अविद्यमाना शिखा इति नास्ति न शिखा शिखा इत्येतावता उदाहरणं लभ्यते खलु शिखा वा अशिखा वा तुल्यमेव भवति यदि बहुभिः न स्यात् तर्हि को लाभः भवति अशिखा इत्यनेन परन्तु यदि बहुभिः स्यात् भवति तत्र उपसर्जनम् इदानीं सार्थक्यं नास्ति इति उच्यते सूत्रसार्थक्यं परन्तु अशिखा इत्युक्तौ बहुव्रीहिसमासे नैव भवति नैतत्पुरुषसमासः नैव भवति तर्हि उपसर्जनस्य प्रतिदानं न भवति उपसर्जनसार्थक्यं न यतः अशिखा इति ह्रस्वाकारान्तपर्यन्तं गत्वा अविद्यमाना शिखा यस्याः सा इति अशिखा ह्रस्वाकारान्तपर्यन्तं गत्वा पुनः टाप्रत्ययः भवेत् अशिखा अत्र तु तथा नास्ति किल नाशिखा नैतत्पुरुषसमासे नाशिखा इत्येव तर्हि शिखा इत्येव उदाहरणं पर्याप्तं शिखा इत्येव उदाहरणं पर्याप्तं अनन्तात् प्रारम्भः नास्ति खलु इति कश्चन श्रमः निरूपणे श्रमः यद्देशु तद्भावेन आगच्छति तत्र क्लेशः नास्ति परम् एवञ्च अनुसर्जनादिसार्थक्यं वक्तुम् अनुसर्जनशब्देव वचनं स्वीकृतव्यः यदि तत्र अजाद्यष्टावति प्रवर्तते किं भवति तत्र अजाद्यष्टावत्येव प्रवर्तते इत्युक्तौ अस्य सूत्रस्य अन्यत्र जातिदार्थ्यमस्ति तस्मात् सूत्रसार्थक्यं नोच्यते पदसार्थक्यमेव उच्यते इति कृत्वा अस्य सूत्रस्य प्रवर्तनं मास्तु इति उच्यते चेत् उपसर्जनायतस्य व्यावृत्तिः नैव समाधानं विशेषशास्त्रम् इति कृत्वा एव मया किमुक्तं उपसर्जनपदं नास्ति उपसर्जनपदं नास्ति उपसर्जनपदं नास्ति चेत् शिखा इत्यत्र ह्रस्वाकारान्तस्य शिखा इत्यत्र किं नीप् स्यात् ईश् स्यात् इति किल प्रश्नः इदानीम् उपसर्जनम् अनुसर्जनम् इति विवक्षा कापि नास्ति टाप् कुतो न प्रवर्तेत इति प्रश्नः सूत्रं व्यर्थं स्यात् इति नास्ति इति मया उच्यते अन्यत्र चालिता अदेव विशेषशास्त्रम् अनन्तरं प्रकृते स्वस्य अवयवीभूतस्य अङ्गम् अवयवीभूतस्य अङ्गम् अवयवः स्वाङ्गम् इति व्युत्पत्त्या कस्यचित् अवयविनः यत् अङ्गं तत् स्वाङ्गम् इति यदि स्वीक्रियते तदा अस्य लक्षणस्य क्वचित् अतिव्याप्तिः क्वचित् अव्याप्तिश्च प्रसज्यते। सुमुखाशाला इत्यत्र अतिव्याप्तिः शोभनं मुखं यस्याः शालायाः सा इति विग्रहे बहुव्रीहि समासे सुमुखाशाला इति भवति।
तत्र मुखपदार्थस्य शालायाः प्रथमभागस्य अर्थात् द्वारभूतस्य अवयवशालाङ्गत्वात् तत्र स्वाङ्गत्वं स्यात्। अवयवी शालायाः स्वाङ्गत्वं अङ्गत्वं स्यात् न अङ्गत्वात् मुखस्य स्वाङ्गत्वं स्यात्। अतः सः अनिष्टः। किञ्च शोभनाः केशाः यस्यां रथ्यायां सा इति विग्रहे बहुव्रीहि समासे सुकेशी रथ्या इति भवति। सुकेशी रथ्या मार्गः। इदानीं स्वाङ्गलक्षणं वक्तुम् अयं प्रयासः एवम् अतिव्याप्तिः अव्याप्तिः अतः स्वाङ्गलक्षणं त्रेधा परिष्कृतः इति शोभना केशाः सन्ति समीचीनः अङ्गम् इत्यस्य तर्हि प्राण्यङ्गमिति विवक्षा नास्ति। प्राण्यङ्गमिति विवक्षा नास्ति। प्राण्यङ्गमेव अवयवी प्राणी भवेत् इति नास्ति। तदेव तद्वक्तुमेव स्वाङ्गलक्षणं परिष्क्रियते। इदानीं भिन्न उदाहरणानि तत्र तु मुखं तु एतादृशमुखं तु कस्यापि प्राणिनः अन्नं नास्ति। अव्याप्तिः दीयते तर्हि प्राण्यङ्गं वा इदं व्यत्यात् प्राणी नास्ति। एवं कदाचित् दृष्टं स्यात् इति अनन्तरं वदामि। एवम् अनन्तरं शोभनाः केशाः यस्यां रथ्यायां सा इति विग्रहे सुकेशी रथ्या इति भवति। न स्यात् तेषां केशानां स्वाङ्गत्वं न स्यात्। स्वाङ्गत्वं नास्ति। अस्ति वो अस्ति इत्युक्तौ अवयवानां तत्र सन्निहिताः सम्बद्धाः इत्येव सयोगसम्बन्धः अस्ति नास्ति वा? सयोगसम्बन्धः अस्ति परन्तु तत्र ङीशिष्टः अन्यथा आगत्य कथञ्चित् नास्ति भोः तत्र कथम् अरुचिः अस्ति चेत् कथञ्चित् रक्षणीयम्। समापनीयम्। अस्माभिः समयः कश्चन भक्षितः इति कृत्वा दशनिमेषपर्यन्तं अतः एतादृशदोषवारणार्थं स्वाङ्गन्त्रे भाष्यकारादिभिः स्वाङ्गन्त्रेधा परिष्कृतः स्वाङ्गत्वं तत्र तानि अत्र प्रदर्शितवान् कौमुदीकारः। अद्रवं मूर्तिमत्स्वाङ्गं प्राणिस्थमविकारजम् अतत्स्थं तत्र दृष्टं च तेन चेत् तत्तथायुतम् इति कारिकया। तत्र अद्रवं मूर्तिमत्स्वाङ्गं प्राणिस्थमविकारजम् इति कारिकायाः प्रथमार्धेन एकं लक्षणम् उक्तं। तत्र न विद्यते द्रवः यस्य तत् अद्रवम् अर्थात् द्रवतारहितम् इत्यर्थः। अनन्तरं मूर्तिः अवयवसंयोगः अस्य अस्ति इति मूर्तिमत्। अनन्तरम् अविकारजम् इत्यस्य रोगादिविकाराजन्यम् इत्यर्थः। अनन्तरं प्राणिस्थम् इत्यस्य प्राणिनि प्राणवति जन्तौ तिष्ठति इति व्युत्पत्त्या प्राणिस्थं
प्राणिनि विद्यमानम् इत्यर्थः। तथा च अद्रवं मूर्तिमत् अविकारजं प्राणिस्थं च यत् तत् स्वाङ्गम् इति प्रथमलक्षणस्य अर्थः। इदानीं चन्द्रमुखी कन्या इत्यादौ मुखादीनां, कन्यायाः पुष्पमाला अतिकेशी इत्यादौ केशादीनां च प्रथमलक्षणानुसारेण स्वाङ्गत्वं भवति। तेषाम् अद्रवत्वात्, मूर्तिमत्वात्, अनन्तरं प्राणिस्थत्वात्, अविकारजत्वात् च। पुष्पमाला विषये अन्यस्याः केशाम् अतिक्रान्ता वर्तते माला। विशिष्टं यदा उच्यते इदानीं तत्रापि जलगर्भम् अपेक्षते एकैकस्य अद्रवम्। अनन्तरं सूत्रे लक्षणे अद्रवम् इत्युक्तत्वात् सुस्वेदा सुखफा इत्यादौ स्वेदादेः स्वाङ्गत्वं न भवति। किमर्थम् इत्युक्ते स्वेदादेः द्रवत्वात्। अनन्तरं मूर्तिमते इत्युक्तत्वात् सुज्ञान इत्यत्र ज्ञानस्य स्वाङ्गत्वं न भवति, तस्य मूर्तिमत्वाभावात्। अनन्तरं अविकारजम् इत्युक्तत्वात् सुशोभ शब्दे शोभपदार्थस्य स्वाङ्गत्वं न भवति, अविकारजत्वात्, विकारजत्वात्, रोगादिविकारजत्वात्। अनन्तरं प्राणिस्थम् इत्युक्तत्वात् सुमुखाशाला इत्यादौ मुखस्य, शालायाः मुखस्य स्वाङ्गत्वं न भवति। किमर्थम् इत्युक्ते शालारूपे अप्राणिनि विद्यमानत्वात् मुखस्य। अतः एवं प्राणिस्थस्यैव स्वाङ्गत्वे रथ्यादिपतितानां केशानां स्वाङ्गत्वं न स्यात्। सुकेशी दीर्घकेशी वा रथ्या इत्यादौ रथ्यास्थकेशादीनां स्वाङ्गत्वं न स्यात्। ततश्च प्रकृतसूत्रेण ङीष् न स्यात्। अत्र सुकेशी रथ्या इत्यादौ रथ्यादिपतितानां केशानामपि स्वाङ्गत्वसिद्धये ते अतत्स्थं तत्र दृष्टं च इति द्वितीयं लक्षणम् उक्तम्। तत्र तत्र प्रथमतः तत्स्थम् इति पदं विव्रियते, अतत्स्थम् इति पदं विव्रियते। तस्मिन् प्राणिनि तिष्ठति इति तत्स्थं, न तत्स्थम् अतत्स्थम् अप्राणिस्थम् इत्यर्थः। ते तत्र दृष्टम् इत्यस्य विवरणं तु एवं तत्र प्राणिनि दृष्टं विद्यमानं। तथा च इदानीम् अप्राणिस्थत्वेपि कदाचित् प्राणिनि दृष्टं चेत् तदपि स्वाङ्गं भवति इति द्वितीयस्य लक्षणस्य अर्थः। दृष्टं चेत् केशः, अतः तस्य स्वाङ्गत्वं भवति इति। सुप्तनेत्रजम् सुमुखा इत्यत्र तत्र न भवति खलु। द्वितीयलक्षणेन कुतो न भवति? इदानीं सुमुखाशाला इत्यत्र यदा सुकेशी रथ्या इत्यत्र स्वाङ्गत्वम् आदाय उक्तम्। इदानीं शालायां कः किं मुखम् अस्ति तत् अन्यार्थः कदाचित् प्राणिनापि अत्र केशशब्दः केशार्धे एव प्राणिन न भवति, प्राणिन न भवति एवं प्रारभ्यते। अनन्तरं तत्र स्वाङ्गत्वसिद्धये द्वितीयलक्षणोक्तं। तस्य कदाचित् इदानीम् अप्राणिस्थत्वेपि कदाचित् प्राणिनं दृष्टं चेत् तदपि स्वाङ्गत्वं भवति, तदपि स्वाङ्गं भवति इति तस्य लक्षणस्य अर्थः। इदानीं रथ्यादिपतितानां केशानाम् इदानीं रथ्यारूपे अप्राणिनि विद्यमानत्वेपि कदाचित् प्राणिनि दृष्टत्वात् तेषां स्वाङ्गत्वं भवति। अतः प्रकृतसूत्रेण ङीष् भवत्येव, सुकेशी रथ्या इति भवत्येव। एवमपि सुस्तनी प्रतिमा इत्यादौ प्रतिमास्थस्तनादिकं स्वाङ्गं न भवति। किमर्थमित्युक्ते कदाचिदपि प्राणिनि न दृष्टम्, अतः
अतः तत्र सुष्ठुनी प्रतिमा इति प्रतिमागतस्तवं स्तरादिकं चित् प्राणिनम् आकृतिविशेषः आकृतिविशेषः। समीचीनम्। अतः तत्र साधनाय तृतीयं लक्षणम् उक्तं तेन चेत् तत् तथायुतम् इति तेन चेत् तत् तथायुतम् इति तत्र आदौ नास्ति वा तेन चेत् तथा अनेन तत् शब्दः आदौ प्रयुज्यते किल न न न तेन चेत् तत् तथायुतम् तेन चेत् तत् तथायुतम् इति इदानीं तत् स्तनादिकं यथा प्राणिना येन प्रकारेण सम्बद्धं तथा अप्राणिना प्रतिमादिनापि तेन प्रकारेणैव सम्बद्धं चेत् तदपि स्वाङ्गं भवति इति अतः प्रकारेण सम्बद्धः इदानीं यत्र भवति वा कदापि कदापि भवति अतः तेन चेत् तत् तथायुतम् इति कथं सङ्गमनीयम् इदानीं येन प्रकारेण अर्थात् यत्र तत् स्तनादिकं येन प्रकारेण वर्तते तेन प्रकारेणैव शब्दार्थः उच्यते तत् एवं स्तनादिना न तत् स्तनादिकं तेन अप्राणि तेन इदानीं तेन भवति सम्बद्धं चेत् तथैव आकृतिविशेषः तादृशी इति भ्रमः कदाचित्